इन्द्रः विष्णोर्यत्परमं पदम्। अनादिनो धाता विधाता धातुरुत्तमः अप्रमेयो श्रीकेशव पद्मनाभो प्रभु विश्वकर्मा स्पष्टा सविष्टस्तव्योध्रुवः अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रबोधस्य उग्रामवित्रं मङ्गलं परम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विश्ववीधन्ये मेधावी विक्रमक्रमः अनुत्तमोदर कृतज्ञः कृतरात्मवान् सुरेशशरणं शर्मा विश्ववेदाः संवत्सरो प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धिः सर्वादिरञ्जनः वृषाकपिरेयात्मा सर्वयोगनिकृतः वसुरसमः सत्यसमात्मा संविदसमः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भौशिरापभृविष्मयो निष्ठिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वदः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जनादिनः अनुभोगेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः।